प्रधानमंत्री नरेंद्र मोदी अद्य सायं 4 मूलाधारित क्षेत्रे केंद्रीय आयव्यय पत्रकस्य प्रभावी कार्यान्वयनाय परामर्शरूपे दृश्यश्रव्यपरान्तर्जालीय माध्यमेन उपवेशनमेकं सम्बोधयिष्यति। उपवेशनेऽस्मिन् प्रमुखवित्तीय संस्थान प्रतिनिधयः भागं ग्रहीष्यन्ति। प्रधानमंत्री नरेंद्र मोदी अद्य महाराजा सुहेलदेव स्मारकस्य चित्तौरा सरोवरस्य विकासकार्यस्य च दृश्यश्रव्यपरान्तर्जालीय माध्यमेन आधारशिलां संस्थापयिष्यति। एषः कार्यक्रमः महाराज्ञः सुहेलदेवस्य जयन्त्युपलक्ष्ये उत्तरप्रदेशस्य बहराइच जनपदे समायोज्यते। देशस्य राष्ट्रीय राजमार्गेषु अद्य प्रभृति सर्वेषु करस्थानकेषु फास्टैग इति अत्याधुनिक करप्रदान व्यवस्था अनिवार्या भविष्यति। सहैव द्रव्यशुल्क करप्रदान व्यवस्था समाप्ता जाता। विश्व स्वास्थ्य संगठनेन ऑक्सफर्ड एस्ट्राजेनेका सूच्यौषधस्य अखिलेपि विश्वे आपत्प्रयोगार्थम् अनुमतिः प्रदत्ता। कोवैक्स कार्यक्रमाय कोविशील्ड सूच्यौषधार्थं प्रदत्ता अनुमतिः। ऊर्जा सौर संसाधन संस्थानस्य महानिदेशकः डॉक्टर अजय माथुरः अन्ताराष्ट्रीय सौर संयुतस्य महानिदेशकत्वेन चितः। अजय माथुरः अस्मै पदाय भारत सर्वकारेण नामित आसीत्। क्रीडावार्तासु चेन्नई नगरे क्रीड्यमानायां द्वितीय निकषस्पर्धायाः तृतीय दिवसे भारतीय द्वितीयपर्यायः 67-200 धावनाङ्कैः सह समाप्तः जातः। इंग्लैंड दलाय विजयो लक्ष्यं 62-400 धावनाङ्कानां वर्तते। अपि च अद्य आराष्ट्रे वसन्तपञ्चमी पर्व सश्रद्धेन सोत्साहेन च आमान्यते। वसन्तोत्सवः प्रकृत्योत्सवो वर्तते। दिवसेऽस्मिन् मातुः सरस्वत्याः विशेषरूपेण आराधनम् अर्चनं च भवति। अभिवादये, अहमस्मि मुकुलः द्विवेदी। अत्र भवतां भवतीनां च स्वागतं डीडी न्यूज़ वार्ता प्रसारणे अस्मिन्। अथ वार्ताः विस्तरेण। प्रधानमंत्री नरेंद्र मोदी अद्य सायं 4 मूलाधारित क्षेत्रे केंद्रीय आयव्यय पत्रकस्य प्रभावी कार्यान्वयनाय परामर्शरूपे दृश्यश्रव्यपरान्तर्जालीय माध्यमेन उपवेशनमेकं सम्बोधयिष्यति। उपवेशनेऽस्मिन् प्रमुख वित्तीय संस्थान प्रतिनिधयः, परामर्शदातारः, विषयविशेषज्ञसहिताः 200 जनाः भागं ग्रहीष्यन्ति। अस्मिन् उन्नतप्रविधौ ध्यानाकर्षणसहितं निवेशाकर्षणसहिताः विषयाः प्रामुख्येन स्थानं सन्धत्ते। प्रधानमंत्री नरेंद्र मोदी अद्य महाराजा सुहेलदेव स्मारकस्य चित्तौरा सरोवरस्य च विकासकार्यस्य च दृश्यश्रव्यपरान्तर्जालीय माध्यमेन आधारशिलां संस्थापयिष्यति। एषः कार्यक्रमः महाराज्ञः सुहेलदेवस्य जयन्त्युपलक्ष्ये उत्तरप्रदेशस्य बहराइच जनपदे समायोज्यते। परियोजनायां सुहेलदेवस्य अश्वारोहि प्रतिमायाः स्थापना, अतिथिभवनस्य विकासः, बालानाम् उद्यान विकाससदृशानि सौविध्यानि सम्मिलितानि सन्ति। अस्य स्मारकस्थलस्य विकासेन देशः महाराज्ञः सुहेलदेवस्य वीर ऐतिहासिक कथाभिः सम्यक् रूपेण परिचितो भविता। एतैः विकासकार्यैः अस्य स्थलस्य पर्यटनक्षमताः संवर्धयिष्यन्ति। देशस्य राष्ट्रीय राजमार्गेषु अद्य प्रभृति सर्वेषु करस्थानकेषु फास्टैग इति अत्याधुनिक करप्रदान व्यवस्था अनिवार्या भविष्यति। सहैव द्रव्यशुल्क करप्रदान व्यवस्था समाप्ता जाता। राजमार्ग मंत्रालयेन स्पष्टीकृतं यत् इयं व्यवस्था करस्थानकेषु शुल्कप्रदान व्यवस्थाम् आधुनिकीकरणे, प्रतीक्षासमय न्यून्यार्थे, यात्रिणां सौविध्ये च मूलाधारिता भविष्यति। राष्ट्रीय राजमार्ग शुल्क अधिनियमानुसारेण यदि वाहनं फास्टैग इत्येतद् विना प्राप्येत तर्हि तदर्थं निर्धारित शुल्कात् अतिरिक्तं द्विगुणितशुल्कं प्रदास्यति। TERI अर्थात ऊर्जा सौर संसाधन संस्थानस्य महानिदेशकः डॉक्टर अजय माथुरः अन्ताराष्ट्रीय सौर संयुतस्य महानिदेशकत्वेन चितः। अजय माथुरः अस्मै पदाय भारत सर्वकारेण नामित आसीत्। असौ अन्ताराष्ट्रीय सौर संयुतस्य 89 देशैः निर्विरोधरूपे चितः। अन्ताराष्ट्रीय सौर संयुतस्य नूतन महानिदेशकरूपे असौ मार्च मासे 15 तारिकायां पदभारं ग्रहीष्यति। एवञ्च एतत् कार्यकालः 4 वर्षीयो भविष्यति। Honored by the faith reposed in me by the Assembly of the International Solar Alliance to lead this alliance into the future. I am ambitious about what
the alliance and its members can achieve together. I look forward to work with all the member countries in integrating solar applications into their country's own energy strategies and to welcoming new members, especially now that the Assembly has enabled universalization of membership to all the UN members. As we look to the future, I look forward to work together with all the members and partners and ensure that we move to a transition to safer and more sustainable and prosperous and equitable future through the use of solar energy. यह प्रशासनेन भू अंतरिक्षीयाः दिङ्निर्देशाः प्रख्यापिताः। अस्मिन् अवसरे एकस्मिन् ट्वीट सन्देशे प्रधानमन्त्रिणा श्रीमोदिना पदक्षेपोऽयं प्रशंसितः। तेन भणितं यत् प्रक्रमोऽयम् आत्मनिर्भरतायाः दिशि महत्त्वपूर्णा वर्तते। अनेन आंकिकीय भारत कार्यक्रमे सहायता सौविध्यं भविष्यति। अपि च नवाचारकर्तृभ्यो निजी सार्वजनिक क्षेत्रेभ्यो अनुसन्धान संस्थाभ्यश्च नैकाः अवसराः उपलब्धाः भविष्यन्ति। एवंच जीविकायै अपि नूतनावसराः उपलब्धाः भवितारः। विज्ञान प्रौद्योगिकी मंत्री डॉक्टर हर्षवर्धनः अस्मिन् अवसरे प्रावोचत् यत् पदक्रमोऽयं मानचित्राणां भू आन्तरिक्षीयानां दत्तभिलेखानां संग्रहणाय महत्त्वपूर्णः वर्तते। डॉक्टर हर्षवर्धनेन एतदपि भणितं यत् अनेन लघु उद्योग व्यापारः तत्सम्बद्धाः व्यापारिणश्च लाभान्विताः भवेयुः। We strongly feel that geospatial data is critical for success of modern industry, offering location-based services such as e-commerce, delivery and logistics, urban transport, and it is also essential for traditional sectors of economy such as agriculture, construction and development, and also mines and minerals. वस्त्रोद्योग मंत्री पदासीनया स्मृति ईरानी वर्यया यह वाणिज्यिक पठसनाख्यस्य षण वितरण योजनायाः शुभारम्भो विहितः। भारतीय पटन निगमेन अस्मै सत्राय 1000 मीट्रिक टनात्मकं प्रामाणिक षण बीजानां वाणिज्यिक वितरणाय विगते एव वर्षे राष्ट्रीय बीज निगमेन सह सन्धौ हस्ताक्षरिताः आसन्। ईरानी वर्यया आराष्ट्रे षणकृषकाणां सहायतायै केन्द्रप्रशासनस्य कार्याणाम् उल्लेखः कुर्वन्ती कथितं यत् षणनिर्मितवस्तूनां पुटकीकरणस्य प्रशासनस्य निर्णयेन 4 लक्षाधिकाः कृषकाः प्रत्यक्षेण लाभान्विताः भविष्यन्ति इति। अगस्त 2020 में जो सिलसिला शुरू हुआ था 60 मीट्रिक टन सीड्स का, वो बढ़कर अगस्त 2020 में संकल्प नया स्थापित हुआ 10,000 क्विंटल हाई यील्ड वेराइटी सर्टिफाइड सीड्स का। आज ये कहते हुए मैं अभिभूत हूं कि आपके इन प्रयासों की वजह से देश के 5 लाख जूट किसानों को फायदा होगा। साल 2014-15 में जूट में एमएसपी 2,400 रुपए था, जो बढ़ के साल 2020-21 में 4,225 रुपए हुआ। दिल्ल्यारक्षिबलेन टूल किट इत्यस्मिन् प्रकरणे महत्त्वपूर्णं कार्यान्वयनं विहितम्। अस्मिन् टूल किट प्रकरणे दिशारवेः निगडन कार्यान्वयनानन्तरम् अधिवक्त्री निकिता जैकबं शान्तनुं विरुध्य च समनादेशप्रपत्रं प्रसारितं। निकिता जैकबः फेब्रुवरी मासानन्तरमेव दिल्ल्यारक्षिबलस्य प्रक्रियातः दूरीभूता वर्तते। अस्मिन् प्रकरणे दिल्ल्यारक्षिबलेन अन्ताराष्ट्रियसम्बद्धरूपे निरीक्षणप्रक्रिया समारब्धा। दिल्ल्यारक्षिबलेन यह वार्ताहरान् सम्बोधयता स्पष्टीकृतं यत् कृषकान्दोलनं तदनन्तरं गणतन्त्रदिवसीय हिंसापार्श्वे नैकाः दिङ्निर्देशाः अन्ताराष्ट्रियरूपे सम्बद्धाः आसन्। अवधेयास्पदं तथ्यमिदं यत् टूल किट इत्यस्मिन् प्रकरणे ट्विटर माध्यमेन कस्यापि अभियानस्य सञ्चालनसम्बद्धाः दिङ्निर्देशाः विषयवस्तूनि च समुपलभ्यन्ते। दिल्ल्यारक्षिबलानुसारि टूल किट माध्यमेन भारतस्य सांस्कृतिक प्रभुतायां केषुचित् दूतावासेषु च आक्रमणयोजना आसीत्। उत्तराखंड राज्ये जलताण्डवस्य अनन्तरम् अद्य 8मे दिवसेपि रक्षोद्धारकार्याणि विधीयन्ते। राष्ट्रीय आपत्प्रबन्धन दलेन तपोवन परियोजनायाः टनल इति भूम्यन्तरे अवरुद्धान् जनान् सुरक्षितुं प्रयत्नो विधीयते। सहैव बैराज मध्येपि अन्वेषण अभियानं प्रारब्धम्।
तत्रैव रैणीग्रामे अन्वेषणाभियानेन साकं वैकल्पिकसेतुनिर्माणकार्यमपि प्रचलति। केन्द्रेण प्रोच्यते यत् देशे साम्प्रतं यावत् 82,00,000 लाभार्थिभ्यः कोविड-19 सूच्यौषधवितरणम् अस्ति कृतम्। स्वास्थ्यमन्त्रालयानुसारि कोविड सूच्यौषधस्य द्वितीयवारं वितरणं पूर्वस्वीकृतेभ्यः जनेभ्यः समारब्धम् अस्ति। अमुना भणितं यत् द्वितीयचरणे अधुना यावत् 68,600,700 स्वास्थ्यकर्मकरेभ्यः कोविड सूच्यौषधमस्ति सम्प्रदत्तं। युगपदेव सूच्यौषधभाण्डारणस्य नयनानयनतन्त्रस्य च सुदृढीकरणमपि कथं विधेयमिति परिचर्चितम् अमुना। अद्य आराष्ट्रे वसन्तपञ्चमी पर्व सश्रद्धेन सोत्साहेन च आमान्यते। वसन्तोत्सवः प्रकृत्योत्सवः वर्तते। दिवसेऽस्मिन् मातुः सरस्वत्याः विशेषरूपेण आराधनम् अर्चनं च भवति। अद्य विद्यार्थिनः, लेखकाः, कलासम्बद्धजनाश्च विशेषतः वाग्देवीं सम्पूजयन्ति। एतत् पर्व श्रीपञ्चमी, ज्ञानपञ्चमी चापि कथ्यते। विद्यालयेषु दिवसेऽस्मिन् सांस्कृतिककार्यक्रमायोजनं भविष्यति। प्रत्येकस्मिन् वर्षे माघशुक्लपक्षे पञ्चम्यां तिथौ वसन्तपञ्चमी पर्व आमान्यते। अस्मिन् दिवसे जनाः पीतवस्त्राणि धारयन्ति, यतोहि एतद् वसन्तस्य प्रतीकत्वेन मन्यते। चेन्नैनगरे क्रीड्यमानायां द्वितीयनिकषस्पर्धायाः तृतीये दिवसे भारतीयो द्वितीयपर्यायः 67-200 धावनाङ्कैः सह समाप्तो जातः। इंग्लैंड वृंदेन च द्वितीयपर्याये त्रिक्रीडकहानिपुरस्सरं 53 धावनाङ्काः समर्जिता। इंग्लैंड दलाय विजयो लक्ष्यं 82-400 धावनाङ्कानां वर्तते। प्रथमपर्यायस्य उत्कृष्टप्रदर्शनानन्तरं आर् अश्विनेन द्वितीये पर्याये शतकीय धावनाङ्कानाम् उत्कृष्टं प्रदर्शनं कृतम्। वार्ता संस्करणम् एतत् सम्पद्यते। अधुना अभिनववार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मङ्गलम्।